श्रीरुद्रसूक्तम्। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवातनुरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंषीः। पुरुखं जगत् शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुंसुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्य धराचीः पराशुभ असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुंहेण ईमहे। असौजो वसर्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृशन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जाम यश्च ते हस्त इखवः। पराता भगवोऽवप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुस्तमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे अस्मन्निधेहितं मा अवतत्यधनुष्ट्वगुं सहस्राक्षसते खुधे। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्टवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः। पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखिमानो गोखुमानो असवेखुरीरिखः। मानो वीरान्रुद्रभामिनो वधीर्हभिखमन्तः सदमित्वा हवामहे। हरिः ॐ।